सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः उत्तरायणः ग्रीष्मऋतुः ज्येष्ठमलमासस्य शुक्लपक्षत्रयोदशी तिथिः भृगुवासरश्च शुकाब्द अष्टाविंशत्यधिक एकपञ्चाशत्शतं विक्रमसंवत् त्रयशीत्यधिक-द्विसहस्रं मई मासस्य 29 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। जे कर्मरे प्रभु हुअन्ति तुष ସେହି କର୍ମକୁ କରନ୍ତୁ ଅଭ୍ୟାସ। ପ୍ରଭୁ ପ୍ରୀତ୍ୟର୍ଥେ ଯେ କର୍ମ କରଇ ପ୍ରଭୁଙ୍କୁ କେବଳ ବାନ୍ଧଇ ସେହି।